अथ एकादशस्कन्धे द्वितीयोऽध्यायः। श्रीशुक उवाच गोविन्दभुजगुप्तायां द्वारवत्यां कुरुद्वः अवात्सीन्नारदो भीक्ष्णं कृष्णोपासनलालसः। को नु राजन्निन्द्रियवान् मुकुन्दचरणाम्बुजं न भजेत् सर्वतो मृत्युरुपास्यम् अमरोत्तमैः। तमेकदा तु देवर्षिं वसुदेवो गृहागतम् अर्चितं सुखमासीनम् अभिवाद्येदमब्रवीत्। वसुदेव उवाच भगवन् भवतो यात्रा स्वस्तये सर्वदेहिनां कृपणानां यथा पित्रोरुत्तमश्लोकवर्त्मनां भूतानां देवचरितं दुःखाय च सुखायैव हि साधूनां त्वादृशाम् अच्युतात्मनां भजन्ति ये यथा देवान् देवा अपि तथैव तान् चायेव कर्म सचिवा साधवो दीनवत्सलाः। ब्रह्मंस्तथापि पृच्छामो धर्मान् भागवतांस्तव यान् श्रुत्वा श्रद्धया मर्त्यो मुच्यते सर्वतो भयात्। अहं किल पुराणन्तं प्रजार्थो भुवि मुक्तिदम् अपूजयं न मोक्षाय मोहितो देवमायया। यथा विचित्रव्यसनाद् भवद्भिर्विश्वतो भयात् मुच्ये मह्यञ्जसैवाद्धा तथा नः शाधि सुव्रत। श्रीशुक उवाच राजन्नेवं कृतप्रश्नो वसुदेवेन धीमता प्रीतस्तं माहदेवर्षिर्हरेः संस्मारितो गुणैः। नारद उवाच सम्यग् एतद्व्यवसितं भवता सात्वतर्षभ यत्पृच्छसे भागवतान् धर्मांस्त्वं विश्वभावनान्। श्रुतोऽनुपठितोऽध्यात आदृतो वानुमोदितः सद्यः पुनाति सद्धर्मो देवविश्वद्रुहोऽपि हि। त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवान् अद्य देवो नारायणो मम। अत्राप्युदाहरन्तीमम् इतिहासं पुरातनम् आर्षभानां च संवादं विदेहस्य महात्मनः। प्रियव्रतो नाम सुतो मनोस्वायम्भुवस्य यः तस्याग्निध्रस्ततो नाभिर्वृषभस्तत्सुतः स्मृतः। तमाहुर्वासुदेवांशं मोक्षधर्मविवक्षया अवतीर्णं सुतशतं तस्यासीद्ब्रह्मपारगम्। तेषां वै भरतो ज्येष्ठो नारायणपरायणः विख्यातं वर्षमेतद्यन् नाम्ना भारतमद्भुतम्। स भुक्तभोगां त्यक्त्वेमां निर्गतस्तपसा हरिम् उपासीनस्तत्पदवीं लेभे वै जन्मभिस्त्रिभिः। तेषां नवर्नवद्वीप पतयोऽस्य समन्ततः कर्मतन्त्रप्रणेतार एकाशीतिर्द्विजातयः। नवा भवन्महाभागा मुनयो ह्यर्थशंसिनः श्रमणा वातरसणा आत्मविद्याविशारदाः। कविर्हरिरन्तरीक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोऽथ द्रुमिलश्चमसः करभाजनः।
त एते भगवद्रूपं विश्वं सदसदात्मकम् आत्मनो व्यतिरेक्येन पश्यन्तो व्यचरन्महीम् अव्याहतेष्टगतयः सुरसिद्धसाध्य गन्धर्वयक्षनरकिन्नरनागलोकान् मुक्ताश्चरन्ति मुनिचारणभूतनाथ विद्याधरद्विजगवां भुवनानि कामम् त एकदा निमे सत्रम् उपजग्मुर्यदृच्छया वितायमानं ऋषिभिरजनाभे महात्मनः तान् दृष्ट्वा सूर्यसङ्काशान् महाभागवतान् नृप यजमानोऽग्न्ययो विप्राः सर्व एवोपतस्थिरे विदेहस्तन्नभिप्रेत्य नारायणपरायणान् प्रीतः सम्पूजयां चक्रे आसनस्थान् यथार्हतः तान् रोचमानान् स्वरुचा ब्रह्मपुत्रोपमान्नव पप्रच्छः परमः प्रीतः प्रश्रयावनतो नृपः विदेह उवाच मन्ये भगवतः साक्षात् पार्षदान् वो मधुद्विषः विष्णोर्भूतानि लोकानां पावनाय चरन्ति दुर्लभो मानुषो देहो देहिनां क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अत आत्यन्तिकं क्षेमं पृच्छामो भवतो नघाः संसारेऽस्मिन् क्षणार्धोऽपि सत्सङ्गस्येवधिर्नृणां धर्मान् भागवतान् ब्रूत यदि न श्रुतये क्षमम् यैः प्रसन्नः प्रपन्नाय दास्यत्यात्मानमप्यजः श्रीनारद उवाच एवं ते निमिना पृष्टा वसुदेवमहत्तमाः प्रतिपूज्या ब्रुवन् प्रीत्या ससदस्य द्विजं नृपम् कविरुवाच मन्ये कुतश्चेद्भयमच्युतस्य पादाम्बुजोपासनमत्र नित्यम् उद्विग्नबुद्धेरसदात्मभावात् विश्वात्मना यत्र निवर्ततेभिः ये वै भगवता प्रोक्ता उपाया ह्यात्मलब्धये अञ्जः पुंसामविदुषां विद्धि भागवतान् हितान् यानास्थाय नरो राजन् न प्रमाद्येत्त कर्हिचित् धावन्निमील्य वा नेत्रे न स्खलेन्न पतेदिह कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वानुसृतस्वभावात् करोति यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्तत् भयं द्वितीयाभिनिवेशतः स्यात् ईशादपेतस्य विपर्ययो स्मृतिः तन्माययातो बुध आभजेत्तं भक्त्यैकयेशं गुरुदेवतात्मा अविद्यमानोऽप्यवभाति हि द्वयो ध्यातुर्धिया स्वप्नमनोरथौ यथा तत्कर्मसङ्कल्पविकल्पकं मनो बुधो निरुन्ध्यादभयं ततः स्यात् शृण्वन् सुभद्राणि रथाङ्गपाणेर्जन्मानि कर्माणि जयानि लोके गीतानि नामानि तदर्थकानि गायन् विलज्जो विचरेदसङ्गः एवं व्रतस्वप्रियनामकीर्त्या जातानुरागो द्रुतचित्त उच्चैः हसत्यथो रोदितिरौतिगायत्युन्मादवनृत्यति लोकबाह्यः खं वायुमग्निं सलिलं महीं च ज्योतींषि सत्त्वानि दिशो द्रुमादीन्
सरित्समुद्रांश्च हरे शरीरं यत्किं च भूतं प्रणमेदनन्यः भक्तिः परेशानुभवो विरक्तिरन्यत्र चैषत्रिक एककालः प्रपद्यमानस्य यथाश्नतः स्युस्तुष्टिः पुष्टिक्षूदपायोऽनुघासम् इत्यच्युतं घ्रिं भजतोऽनुवृत्त्या भक्तिर्विरक्तिर्भगवत्प्रबोद्धः भवन्ति वै भागवतस्य राजंस्ततः परं शान्तिमुपैति साक्षात्। राजोवाच अथ भागवतं ब्रूत यद्धर्मो यादृशो नृणां यथाचरति यद्ब्रूते यैर्लिङ्गैर्भगवत्प्रियः। हरिर्उवाच सर्वभूतेषु यः पश्येद् भगवद्भावमात्मनः भूतानि भगवत्यात्मन्येष भागवतोत्तमः। ईश्वरे तदधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपोपेक्षा यः करोति स मध्यमः। अर्चायामेव हरये पूजां यः श्रद्धयेहते न तद्भक्तेषु चान्येषु स भक्तः प्राकृतः स्मृतः। गृहीत्वापीन्द्रियैरर्थान् यो न द्वेष्टि न हृष्यति विष्णोर्मायामिदं पश्यन् स वै भागवतोत्तमः। देहेन्द्रियप्राणमनोधियां यो जन्माप्ययक्षुद्भयतर्षकृच्छ्रैः संसारधर्मैरविमुह्यमानः स्मृत्या हरेद्भागवतः प्रधानः। न कामकर्मबीजानां यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै भागवतोत्तमः। न यस्य जन्म कर्माभ्यां न वर्णाश्रमजातिभिः सज्जतेऽस्मिन्नहं भावो देहे वै स हरेः प्रियः। न यस्य स्वः पर इति वित्तेष्वात्मनि वाभिदा सर्वभूतसमशान्तः स वै भागवतोत्तमः। त्रिभुवनविभवहेतवेऽप्यकुण्ठ स्मृतिरजितात्मा सुरादिभिर्विमृग्यात् न चलति भगवत्पदारविन्दाल् लवनिमिषार्धम् अपि यः स वैष्णवाघ्र्यः। भगवत उरुविक्रमाङ्घ्रिशाखा नखमणिचन्द्रिकया निरस्ततापे हृदि कथमुपसीदतां पुनः स प्रभवति चन्द्र इवोदितेऽर्कतापः। विसृजति हृदयं न यस्य साक्षाद् धरिरवशाभिहितोऽप्यघौघनाशः प्रणयरसनयाद्धृताङ्घ्रिपद्मः स भवति भागवतप्रधान उक्तः। इति श्रीमद्भागवते महापुराणे पारमहंसायां संहितायाम् 11 स्कन्धे 2 अथ 11 स्कन्धे 3 राजोवाच परस्य विष्णोरीशस्य मायिनामपि मोहिनीं मायां वेदितुमिच्छामो भगवन्तो ब्रुवन्तु नः। नानुतृप्येजुषन्युष्मद् वचो हरिकथामृतं संसारतापनिस्तप्तो मर्त्यस्तत्तापभेषजम्। अन्तरिक्ष उवाच एभिर्भूतानि भूतात्मा महाभूतैर्महाभुज ससर्जोच्छावचान्याद्यः स्वमात्रात्मप्रसिद्धये। एवं सृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकधा दशधात्मानं विभजञ्जुषते गुणान्। गुणैर्गुणान् स भुञ्जान आत्मप्रत्योदितैः प्रभुः मन्यमान इदं सृष्टं
आत्मानं इह सज्जते कर्माणि कर्मभिः कुर्वन् सन्निमित्तानि देहभृत् तत्तत् कर्मफलं गृह्णन् भ्रमतीह सुखेतरम् इत्थं कर्मगतिर्गच्छन् बह्वभद्रवहाः पुमान् आभूतसम्प्लवात् सर्ग प्रलयावश्नुते वशः धातुः पप्लव आसन्ने व्यक्तं द्रव्यगुणात्मकम् अनादिनिधनः कालो ह्यव्यक्तायापकर्षति शतवर्षा ह्यनावृष्टिर्भविष्यत्युल्बणा भुवि तत्कालोपचितोष्णार्को लोकां स्त्रीन् प्रतपिष्यति पातालतलमारभ्य सङ्कर्षणमुखानलः दहन्नूर्ध्वशिखो विश्ववर्धते वायुनेरितः संवर्तको मेघगणो वर्षति स्म शतं समाः धाराभिर्हस्तिहस्ताभिर्लीयते सलिले विराट् ततो विराजम् उत्सृज्य वैराजः पुरुषो नृप अव्यक्तं विशते सूक्ष्मं निरिन्धन इवार्णलः वायुनाहृतगन्धा भूः सलिलत्वाय कल्पते सलिलं तद्धृतरसं ज्योतिष्ट्वायोपकल्पते हृतरूपं तु तमसा वायौ ज्योतिः प्रलीयते हृतस्पर्शोऽवकाशेन पायुर्नभसि लीयते कालात्मना हृतगुणं नभ आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सह वैकारिकैर्नृप प्रविशन्ति ह्यहङ्कारं स्वगुणैरहमात्मनि एषा माया भगवतः सर्गस्थित्यन्तकारिणी त्रिवर्णा वर्णितास्माभिः किं भूय श्रोतुमिच्छसि राजोवाच यथैतामैश्वरीं मायां दुस्तरामकृतात्मभिः तरन्त्यञ्जस्थूलधियो महर्ष इदमुच्यताम् प्रबुद्ध उवाच कर्माण्यारभमाणानां दुःखहत्यै सुखाय च पश्येत् पाकविपर्यासं मिथुनीचारिणां नृणाम् नित्यार्तिदेन वित्तेन दुर्लभेनात्ममृत्युना गृहापत्याप्तपशुभिः का प्रीतिः साधितैश्चलैः एवं लोकं परं विद्यान् नश्वरं कर्म निर्मितं सतुल्यातिशयध्वंसं यथा मण्डलवर्तिनाम् तस्माद् गुरुं प्रपद्येत जिज्ञासुश्रेयमुत्तमम् शाब्दे परे च निष्णातं ब्रह्मण्युपशमाश्रयम् तत्र भागवतान् धर्मान् शिक्षेद्गुर्वात्मदैवतः अमाययानुवृत्त्यायैस्तुष्येदात्मात्मदोहरीः सर्वतो मनसो सङ्गम् आदौ सङ्गं च साधुषु दयां मैत्रीं प्रश्रयं च भूतेष्वद्धा यथोचितम् शौचं तपस्तितिक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यं अहिंसां च समत्वं द्वन्द्वसंज्ञयोः सर्वत्रात्मेश्वरान्वीक्षां कैवल्यमनिकेततां विविक्तचिरवसनं सन्तोषं येन केनचित् श्रद्धां भागवते शास्त्रे निन्दामन्यत्र चापि हि मनोवाक्कर्मदण्डं च सत्यं शमदमावपि श्रवणं कीर्तनं ध्यानं हरेरद्भुतकर्मणः जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम् इष्टं दत्तं तपो जप्तं वृत्तं यच्चात्मनः प्रियं
दारान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम्। एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदं परिचर्यां चोभयत्र महत्सूनुषु साधुषु। परस्परानुकथनं पावनं भगवद्यशः मिथो रतिर्मिथस्तुष्टिर्निवृत्तिर्मिथ आत्मनः। स्मरन्तः स्मारयन्तश्च मिथो गौगहरं हरिं भक्त्या सञ्जातया भक्त्या बिभ्रत्युत्पुलकां तनुं। क्वचिद्रुदन्त्यच्युतचिन्तया क्वचिद् धसन्ति नन्दन्ति वदन्त्यलौकिकाः। नृत्यन्ति गायन्त्यनुशीलयन्त्यजं भवन्ति तूष्णीं परमेत्य निर्वृताः। इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्थया नारायणपरो मायाम् अञ्जस्तरति दुस्तराम्। राजोवाच नारायणाभिधानस्य ब्रह्मणः परमात्मनः निष्ठामर्हत नो वक्तुं यूयं हि ब्रह्मवित्तमाः। पिप्पलायन उवाच स्थित्युद्भवप्रलयहेतुरहेतुरस्य यत्स्वप्नजागरसुषुप्तिषु सद्बहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परं नरेन्द्र। नैतन्मनो विशति वागुतचक्षुरात्मा प्राणेन्द्रियाणि च यथानलमर्चिषस्वाः। शब्दोऽपि बोधकनिषेधतयात्ममूलम् अर्थोक्तमाहयधृतेन निषेधसिद्धिः। सत्त्वं रजस्तम इति त्रिवृदेकमादौ सूत्रं महानहमिति प्रवदन्ति जीवं। ज्ञानक्रियार्थफलरूपतयोरुशक्ति ब्रह्मैव भाति सदसच्च तयोः परं यत्। नात्मा जजाननमर्ष्यति नैधतेऽसौ न क्षीयते सवनविद्व्यभिचारिणां हि। सर्वत्र शश्वत् अनपायुपलब्धिमात्रं प्राणो यथेन्द्रियबलेन विकल्पितं सत्। अण्डेषु पेशिषु तरुष्व विनिश्चितेषु प्राणो हि जीवमुपधावति तत्र तत्र। सन्ने यदिन्द्रियगणे हमि च प्रसुप्ते कूटस्थ आशयमृते तदनुस्मृतिर्नः। यर्ह्यब्जनाभचरणैषणयोरुभक्त्या चेतो मलानि विधमेद्गुणकर्मजानि तस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षाद्यथामलदृशो सवितृप्रकाशः। राजोवाच कर्मयोगं वदत नः पुरुषो येन संस्कृतः विधूयेहाशु कर्माणि नैष्कर्म्यं विन्दते परम्। एवं प्रश्नं ऋषीन् पूर्वम् अपृच्छं पितुरन्तिके नाब्रूवन् ब्रह्मणः पुत्रास्तत्र कारणमुच्यताम्। आविर्होत्र उवाच कर्मा कर्म विकर्मेति वेदवादो न लौकिकः। वेदस्य चेश्वरात्मत्वात् तत्र मुह्यन्ति सूरयः। परोक्षवादो वेदोऽयं बालानामनुशासनं कर्म मोक्षाय कर्माणि विधत्ते ह्यगदं यथा। नाचरेद्यस्तु वेदोक्तं स्वयमज्ञोचितेन्द्रियः विकर्मणा ह्यधर्मेण मृत्योर्मृत्युमुपैति सः। वेदोक्तमेव कुर्वाणो निस्सङ्गोऽर्पितमीश्वरे नैष्कर्म्यं लभते सिद्धिं रोचनार्था फलश्रुतिः। य आशु हृदयग्रन्थिं निर्जिहीर्षुः परात्मनः
विधिनोपचरेद्देवं तन्त्रोक्तेन च केशवम् लब्ध्वानुग्रह आचार्य तेन सन्दर्शितागमः महापुरुषमभ्यर्चेन् मूर्त्याभिमतयात्मनः शुचिः सम्मुखमासीनः प्राणसंयमनादिभिः पिण्डं विशोध्य सन्न्यास कृतरक्षोर्चयेद्धरिम् अर्चादौ हृदये चापि यथा लब्धोपचारकैः द्रव्यक्षित्यात्मलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् पाद्यादीनुपकल्प्यात्थ सन्निधाप्यसमाहितः हृदादिभिः कृतन्यासो मूलमन्त्रेण चार्चयेत् साङ्गोपाङ्गां सपार्षदां तां मूर्तिं स्वमन्त्रतः पाद्याघ्याचमनीयाद्यैः स्नानवासो विभूषणैः गन्धमाल्याक्षतस्रग्भिर्धूपदीपोपहारकैः साङ्गं सम्पूज्य विधिवत् स्तवैस्तुत्वा नमेद्धरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजयेद्धरेः शेषामाधाय शिरसा स्वधाम्युद्वास्य सत्कृतम् एवम् अग्न्यर्कतो यादात् अथितौ हृदये च यः यजतीश्वरमात्मानम् अचिरान्मुच्यते हि सः इति श्रीमद्भागवते महापुराणे पारमहंसायां संहितायाम् 11 स्कन्धे तृतीयोऽध्यायः। अथ 11 स्कन्धे चतुर्थोऽध्यायः। राजोवाच यानि यानीह कर्माणि यैर्यै स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः। द्रुमिल उवाच यो वा अनन्तस्य गुणाननन्तान् अनुक्रमिष्यन् स तु बालबुद्धिः रजांसि भूमेर्गणयेत् कथञ्चेत् कालेन नैवाखिलशक्तिधाम्नः। भूतैर्यदा पञ्चभिरात्मसृष्टैः पुरं विराजं विरचय्य तस्मिन् स्वांशेन विष्टः पुरुषाभिधानम् अवापनारायण आदिदेवः। यत्काय एष भुवनत्रयसन्निवेशो यस्येन्द्रियैस्तनुभृतामुभयेन्द्रियाणि ज्ञानं स्वतः श्वसनतो बलमोजईहा सत्त्वादिभिः स्थितिलयोद्भव आदिकर्ता आदावभूच्छतधृती रजसास्य सर्गे विष्णुस्थितौ क्रतुपतिर्द्विजधर्मसेतुः रुद्रोऽप्ययाय तमसा पुरुषः स आद्य इत्युद्भवस्थितिलयाः सततं प्रजासु धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नरर्षिप्रवरः प्रशान्तः नैष्कर्म्यलक्षणमुवाच चचार कर्म योऽद्यापि चास्तऋषिवर्यनिषेविताङ्घ्रिः इन्द्रो विशङ्क्य मम धाम जिघृक्षतीति कामं न्ययुङ्क्तसगणं सबदर्युपाख्यं गत्वाप्सरो गणवसन्तसुमन्दवाक्तैः स्त्रीप्रेक्षणेषुभिरविध्यदतन्महिज्ञः विज्ञाय शक्रकृतमक्रममादिदेवः प्राह प्रहस्य गतविस्मय एजमानान् मा भैर्विभो मदनमारुतदेववद्धो गृह्णीतनो बलिमशून्यमिमं कुरुध्वम् इत्थं ब्रुवत्यभयदे नरदेवदेवाः सव्रीडनं रशिरसः सघृणं तमूचुः नैतद्विभो त्वयि परे विकृते विचित्रं स्वारामधीरनिकरानतपादपद्मे त्वां सेवतां सुरकृता बहवोऽन्तरायाः
स्वौको विलङ्घ्य परमं व्रजतां पदं ते नान्यस्य बर्हिषि बलीं ददतः स्वभागान् धत्ते पदं त्वमविताय दिविघ्नमूर्ध्नि क्षुत्तृत्विकालगुणमारुतजैफशैष्णान् अस्मान् अपारजलधीन् न तितीर्य केचित् क्रोध्यस्य यान्ति विफलस्य वशं पदे गोर्मज्जन्ति दुश्चरतपश्च विथोत्सृजन्ति इति प्रगृणतां तेषां स्त्रियोऽत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां स्वर्चिताः कुर्वतिर्विभुः ते देवानुचरा दृष्ट्वा स्त्रियश्रीरिव रूपिणीः गन्धेन मुमुहुस्तासां रूपौदार्यहतः श्रियः तानाह देवदेवेशः प्रणतान् प्रहसन्निव आसामेकतमां वृन्ध्वं सवर्णां स्वर्गभूषणाम् ओ विद्यादेशमादाय नत्वा तं सुरवन्दिनः उर्वर्षीमप्सरश्रेष्ठं पुरस्कृत्य दिवं ययुः इन्द्रायानम्य सदसि शृण्वतां त्रिदिवौकसाम् ऊचूर्नारायणबलं शक्रस्तत्रास विस्मितः हंसस्वरूप्यवदच्युत आत्मयोगं दत्तः कुमारऋषभो भगवान् पितानः विष्णुः शिवाय जगतां कलयावतीर्णस्तेनाहृता मधुभिदा श्रुतयो हयास्ये गुप्तोऽप्यये मनुरिलौषधयश्च मात्स्ये क्रौडे हतोदितिज उद्धरताम्बसक्ष्माम् कौर्मे धृतोऽमृतोन्मथने स्वपृष्ठे ग्राहात् प्रपन्नमिभराजममुञ्चदार्तम् संस्तुन्वतो निपतितान् श्रमणान् ऋषींश्च शक्रं च वृत्रवधतस्तमसि प्रविष्टम् देवस्त्रियोऽसुरगृहे पिहिता अनाथा जघ्ने सुरेन्द्रमभयाय सतां नृसिंहे देवासुरयुधि च दैत्यपतीं सुरार्थे हत्वान्तरेषु भुवनान्यदधात्कलाभिः भूत्वाथवामन इमामहरद्बलेक्ष्मां याज्ञाच्छलेन समदाददिते सुतेभ्यः निःक्षत्रियामकृतगां च स्त्रिसप्तकृत्वो रामस्तु हैहयकुलाप्यय भार्गवाग्निः सोऽब्धिं बबन्ध दशवक्त्रमहंसलङ्कं सीतापतिर्जयति लोकमलघ्नकीर्तिः भूमेर्भरावतरणाय यदुष्वजन्म जातः करिष्यति सुरैरपि दुष्कराणि वादैर्विमोहयति यज्ञकृतो तदर्हान् शूद्रान् कलौ क्षितिभुजोऽन्यहनिष्यदन्ते एवं विधानि जन्मानि कर्माणि च जगत्पतेः भूरिणी भूरि यशसो वर्णितानि महाभुज इति श्रीमद्भागवते महापुराणे पारमहंसायां संहितायाम् 11 स्कन्धे 4 अथ 11 स्कन्धे 5 राजोवाच भगवन्तं हरिं प्रायो न भजन्त्यात्मवित्तमाः तेषामशान्तकामानां का निष्ठा विदितात्मनाम् चमस उवाच मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह 4 जज्ञिरे वर्णा गुणैर्विप्रादयः पृथक् य एषां पुरुषं साक्षात् आत्मप्रभवमीश्वरं न भजन्त्यवजानन्ति स्थानात् भ्रष्टाः पतन्त्यधः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयश्चैव
तेनुकम्प्या भवादृशाम् विप्रो राजन्यवैश्यौ हरेः प्राप्ताः पदान्तिकम् श्रौतेन जन्मनाथापि मुह्यन्त्यां न्यायवादिनः कर्मण्यकोविदास्तब्धा मूर्खाः पण्डितमानिनः वदन्ति चाटुकान् मूढा ययामाद्व्यागिरोत्सुकाः रजसा घोरसङ्कल्पाः कामुका अहिमन्यवः दाम्भिकामानिनः पापा विहसन्त्यच्युतप्रियान् वदन्ति ते न्योन्यमुपासितस्त्रियो गृहेषु मैथुन्यपरेषु चाशिषः यजन्त्यसृष्टान्नविधानदक्षिणं वृत्यै परं घ्नन्ति पशून् तद्विदः श्रिया विभूत्याभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्मयेनान्धधियः सहेश्वरान् सतो वमन्यन्ति हरिप्रियान् खलाः सर्वेषु शश्वत्तनुभृत्स्वस्थितं यथा खमात्मानमभीष्टमीश्वरं वेदोपगीतं च न शृण्वते बुधा मनोरथानां प्रवदन्ति वार्तया लोके व्यवायामिषमध्यसेवा नित्या हि जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञ सुराग्रहैराशु निवृत्तिरिष्टा धनं च धर्मैकफलं यतो वै ज्ञानं स विज्ञानमनुप्रशान्ति गृहेषु युञ्जन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यम् यद्घ्राणभक्षो विहितः सुरायास्तथा पशोरालभनं न हिंसा एवं व्यवायः प्रजया नरत्या इमं विशुद्धं न विदुस्वधर्मम् ये त्वनेवं विदो सन्तः स्तब्धाः सदभिमानिनः पशून् द्रुह्यन्ति विश्रब्धाः प्रीत्या खादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानं हरिमीश्वरं मृतके सानुबन्धेऽस्मिन् बद्धस्नेहाः पतन्त्यधः ये कैवल्यमसम्प्राप्त ये चातीताश्च मूढतां त्रैवर्गिका ह्यक्षणिका आत्मानं घातयन्ति ते एत आत्महनो शान्ता अज्ञाने ज्ञानमानिनः सीदन्त्यकृतकृत्या वै कालध्वस्तमनोरथाः हित्वात्ममायारचिता गृहापत्यसुहृत्स्त्रियः तमो विशन्त्यनिच्छन्तो वासुदेवपरान्मुखाः राजोवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः नाम्ना वा केन विधिना पूज्यते तदिहोच्यताम् करभाजन उवाच कृतं त्रेता द्वापरं च कलिरित्येषु केशवः नानावर्णाभिधाकारो नानैव विधिनेज्यते कृते शुक्लश्चतुर्बाहुर्जटिलो वल्कलाम्बरः कृष्णाजीनोपवीत्राक्षान् बिभ्रद्दण्डकमण्डलो मनुष्यास्तु तदा शान्ता निर्वैरः सुहृदः समाः यजन्ति तपसा देवं शमेन च दमेन च हंसः सुपर्णो वैकुण्ठो धर्मो योगेश्वरो मनः ईश्वरः पुरुषो व्यक्तः परमात्मेति गीयते त्रेतायां रक्तवर्णोऽसौ चतुर्बाहुस्त्रिमेखलः हिरण्यकेशस्त्रय्यात्मा सृक्सृवाद्युपलक्षणः तं तदा मनुजा देवं सर्वदेवमयं हरिं यजन्ति विद्यया त्रय्या धर्मिष्ठा ब्रह्मवादिनः
विष्णुर्यज्ञः पृश्निगर्भः सर्वदेव उरुक्रमः वृषा कपिर्जयन्तश्च उरुगाय इतीर्यते द्वापरे भगवान् क्ष्यामः पीतवासा निजायुधः श्रीवत्सादिभिरङ्कैश्च लक्षणैरुपलक्षितः तं तदा पुरुषं मर्त्या महाराजोपलक्षणं यजन्ति वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नायानिरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापर उर्वीश स्तुवन्ति जगदीश्वरं नानातन्त्रविधानेन कलावपि तथा शृणु कृष्णवर्णं त्विषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञैः सङ्कीर्तनप्रायैर्यजन्ति हि सुमेधसः ध्येयं सदा परिभवघ्न अभीष्टदोहं तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् त्यक्त्वा सुदुस्त्यजसुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यदगादरण्यं मायामृगं दयितयेप्सितमन्वधावद् वन्दे महापुरुषते चरणारविन्दम् एवं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मनुजैर्युज्यते राजन् श्रेयसामीश्वरो हरिः कलिं सभाजयन्त्यार्या गुणज्ञाः सारभागिनः यत्र सङ्कीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते न ह्यतः परमो लाभो देहिनां भ्राम्यतामिह यतो विन्देत परमां शान्तिं नश्यति संसृतिः कृतादिषु प्रजा राजन् कलाविच्छन्ति सम्भवं कलौ खलु भविष्यन्ति नारायणपरायणाः क्वचित् क्वचिन्महाराज द्रविडेषु च भूरिशः तां प्रपर्णी नदी यत्र कृतमालापयस्विनी कावेरी च महापुण्या प्रतीची च महानदी ये पिबन्ति जलं तासां मनुजा मनुजेश्वर प्रायो भक्ता भगवती वासुदेवे मलाशयाः देवर्षिभूताप्तनृणां पितॄणां न किङ्करो नायमृणी च राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजतः प्रियस्य त्यक्तान्यभावस्य हरिः परेशः विकर्म यच्चोत्पतितं कथञ्चेद् धुनोति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवतानित्थं श्रुत्वाथ मिथिलेश्वरः जायन्ते यान्मुनीन् प्रीतः सोपाध्यायो ह्यपूजयत् ततोऽन्तर्दधिरे सिद्धा सर्वलोकस्य पश्यतः राजा धर्मानुपातिष्ठन् अवाप परमां गतिम् तमप्येतान् महाभाग धर्मान् भागवतान् श्रुतान् आस्थितः श्रद्धया युक्तो निस्सङ्गो यास्यसे परम् युवयोः खलु दम्पत्यो यशसा पूरितं जगत् पुत्रतामगमद्यद्वां
भगवानीश्वरो हरिः दर्शनालिङ्गनालापैः शयनासनभोजनैः आत्मा वां पावितः कृष्णे पुत्रस्नेहं प्रकुर्वतोः वैरेणयं नृपतयः शिशुपालपौण्ड्र शाल्वादयो गतिविलासविलोकनाद्यैः ध्यायन्त आकृतधियः शयनासनादौ तत्साम्यमापुरनुरक्तधियां पुनः किम् मापत्यबुद्धिम् अकृथा कृष्णे सर्वात्मनीश्वरे मायामनुष्यभावेन गूढैश्वर्ये परे व्यये भूभारासुरराजन्य अन्तवे गुप्तये सताम् अवतीर्णस्य निर्वृत्यै यशो लोके वितन्यते। श्रीशुक उवाच एतच्छ्रुत्वा महाभागो वसुदेवोऽतिविस्मितः देवकी च महाभागा जहतुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयेद्यः समाहितः स विधूयेह शमलं ब्रह्मभूयाय कल्पते। इति श्रीमद्भागवते महापुराणे पारमहंसायां संहितायाम् 11 स्कन्धे 5मोऽध्यायः।